Thank you.
सम्पदमिति सम्पदम् दिवि ते जन्म जन्म ते दिवि ते जन्म ते जन्म परमं परमं जन्म ते जन्म परमं जन्म परमं अंतरिक्षे परमं जन्म परमं अंतरिक्षे परमं परमं अंतरिक्षे अंतरिक्षे परमं परमं अंतरिक्षे तव अंतरिक्षे तव नाभिर्नाभिस्तवान्तरिक्षे तव नाभिस्तव तव नाभिर्पृथिव्यां नाभिस्तव तव नाभिर्पृथिव्यां अधियो निर्यो निरध्यधियो निरिद्यो निरध्यधियो निरिदे यो निरिद्यो निर्यो निरिदे इदिदीदे युञ्जाधाग्रासभग्रासभै युञ्जाधामै युञ्जाधाग्रासभै युवै युवग्रासभै युञ्जाधामै युञ्जाधाग्रासभै युवम् रासभै युवै युवग्रासभग्रासभै युवमस्मिन् अस्मिन् युवग्रासभग्रासभै युवमस्मिन् युवै युवमस्मिन् यामेऽस्मिन् युवै युवमस्मिन् अस्मिन् यामेऽस्मिन् यामे वृषण्वसो यामेऽस्मिन् यामे वृषण्वसो यामे वृषण्वसो इति वृषण्वसो अग्निं भरन्तमग्निमग्निं भरन्तमस्मयुमस्मयुं भरन्तमग्निमग्निं भरन्तमस्मयुमस्मयुं भरन्तमस्मयुम् अस्मयुमित्यस्मायुम् यो मे तवस्तरं योगे तवस्तरं वाजे तवस्तरं योगे तवस्तरं वाजे योगे तवस्तरं वाजे तवस्तरं वाजे हवामहे वाजे तवस्तरं वाजे हवामहे तवस्तरमिति तवः तरं वाजे हवामहे वाजे हवामहे हवामहमिति हवामहे सखाय इन्द्रमिन्द्रस्य सखाय इन्द्रमोदय इन्द्रस्य सखाय इन्द्रमोदये इन्द्रमिन्द्रमोदये ओदयरिद्योदये रुद्रस्य
स्वस्तिकं योनिः स्वस्तिकं योनि स्वस्तिकं योनिः स्वस्तिकं योनिरभयान्यभयानि स्वस्तिकं योनिः स्वस्तिकं योनिरभयानि स्वस्तिकं योनिरभयान्यभयानि स्वस्तिकं योनि स्वस्तिकं योनिरभयानि कृण्वन्नभयानि स्वस्तिकं योनि स्वस्तिकं योनिरभयानि कृण्वन् स्वस्तिकं योनिः स्वस्ति
सभास्थे महति चक्षुषा चक्षुषा महति महति चक्षुषानि चक्षुषा महति महति चक्षुषानि चक्षुषानि चक्षुषा चक्षुषानि चिकीर्षते चिकीर्षते चक्षुषा चक्षुषानि चिकीर्षते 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 आक्रम्य वाजं वाजं आक्रम्य वाजं पृथिवीं पृथिवीं वाजं आक्रम्य वाजं पृथिवीं आक्रम्य वाजं पृथिवीं पृथिवीं वाजं पृथिवीं अग्निं पृथिवीं वाजं पृथिवीं अग्निं पृथिवीं पृथिवीं अग्निमिच्छेच्छाग्निं पृथिवीं अग्निमिच्छा अग्निमिच्छेच्छाग्निमग्निमिच्छ रुजा रुजेच्छाग्निमग्निमिच्छ रुजा इच्छ रुजा रुजेच्छेच्छ रुजा त्वं रुजेच्छेच्छ रुजा त्वं रुजा रुजा त्वं त्वमिति त्वं भूमेर्भृत्वाय भृत्वाय भूमेर्भृत्वाय नो भृत्वाय भूमेर्भृत्वाय नः भृत्वाय नो भृत्वाय नो ब्रूहि नो भृत्वाय नो ब्रूहि नो ब्रूहि नो ब्रूहि यतो ब्रूहि नो ब्रूहि यतः ब्रूहि यतो ब्रूहि यतो खने मयतो ब्रूहि यतः खने मखने मयतो यतः खने मतन्तं खने मयतो यतः खने मतं खने मतन्तं खने मखने मतं भयन्तं खने मखने मतं भयं तं भयं तं भयमिति भयं द्यौस्ते ते द्यौस्ते पृष्ठं ते द्यौस्ते पृष्ठं ते पृष्ठं ते पृष्ठं पृथिवी पृष्ठं ते पृष्ठं पृथिवी पृष्ठं पृथिवी पृष्ठं पृथिवी तदस्थं पृथिवी पृष्ठं पृथिवी तदस्थं पृथिवी तदस्थं पृथिवी तदस्थमात्मा तदस्थं पृथिवी तदस्थमात्मा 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 अन्तरिक्षमात्मा तदस्थमात्मा अन्तरिक्षं तदस्थमिति सदास्थम् आत्मान्तरिक्षमात्मान्तरिक्षं समुद्रस्तमुद्रोऽन्तरिक्षमात्मान्तरिक्षं समुद्रः अन्तरिक्षं समुद्रस्तमुद्रोऽन्तरिक्षमन्तरिक्षं समुद्रो योनिः समुद्रोऽन्तरिक्षमन्तरिक्षं समुद्रो योनिः समुद्रो योनिः समुद्रस्तमुद्रो योनिः योनिरिति योनिः वीक्षाय चक्षुषा वीक्षाय चक्षुषा त्वं चक्षुषा वीक्षाय चक्षुषा त्वं वीक्षायेति वीक्षाय चक्षुषा त्वं चक्षुषा त्वमभ्यभित्वं चक्षुषा त्वमभि त्वमभ्यभित्वं त्वमभितिष्ठा अभितिष्ठा प्रदन्यतस्तिष्ठा प्रदन्यतः प्रदन्यतः प्रदन्यत इति प्रदन्यतः रुद्रामो रुद्रामहते महते रामो रुद्रामहते राममहते महते रामहते सौभगाय महते रामहते सौभगाय महते सौभगाय महते सौभगाय अस्मात् सौभगाय महते सौभगाय अस्मात् सौभगाय अस्मादास्थानादस्मात् सौभगाय अस्मादास्थानात् द्रविणोदा आस्थानादस्मादास्थानात् द्रविणोदाः
सुमतो सुमतो स्याम स्याम सुमतो पृथिव्याः पृथिव्याः सुमतो स्याम स्याम सुमतो पृथिव्याः सुमतो पृथिव्याः पृथिव्याः सुमतो सुमतो पृथिव्याः अग्निमग्निं पृथिव्याः सुमतो सुमतो पृथिव्याः अग्निं सुमता इति सुमतो पृथिव्याः अग्निमग्निं पृथिव्याः पृथिव्याः अग्निं घनं दग्धनं नोऽग्निं पृथिव्याः पृथिव्याः अग्निं घनं दः अग्निं घनं दग्धनं नोऽग्निमग्निं घनं द उपस्थ उपस्थे घनं नोऽग्निमग्निं घनं द उपस्थे घनं द उपस्थ उपस्थे घनं दग्धनं द उपस्थे अस्या अस्या उपस्थे घनं दग्धनं द उपस्थे अस्याः उपस्थे अस्या अस्या उपस्थ उपस्थे अस्याः उपस्थ इत्युपस्थे अस्या इत्यस्याः ॐ श्रीगुरुभ्यो नमः हरिः ॐ गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः श्रीदसादनम् स विशासजन्मना स पुत्रैर्वाजं भरते धनादभिः देवानायः पितरभाविवासति श्रद्धापना हविषा ब्रह्मणस्पतिम् सरस्वती वाजे भर्वाजिनीवती धेनामभित्र्यवधू दिवो बृहतः पर्वतादा सरस्वती ददागन्तु यज्ञम् हवं देवी शुशाणाभृताजी शक्मान् नो वाचमुषती शृणोतु सोमस्य ऋषिः ऋषिरसि असितपा इवमे ऋषिः षड्भुजात् अमृतमसि पाहि दित्योर्मा पाहि नमुजे शिरः शिर इति शिरः सोमो राजा राजा वरुणः वरुणो देवाः देवधर्मसुभः धर्मसुभश्च धर्मसुभ इति धर्मसुभः इति ये देवाचं वाचकं सुबन्ता सुबन्तान्ते प्राणं प्राणकं सुबन्ता प्राणमिति प्राणं सुबन्तान्ते श्रोत्रकं सुबन्तां सोमस्य तेजसा सूर्यस्य वर्चसेन्द्रस्येन्द्रियेण मित्रावरुणयोः मित्रावरुणयोरिति मित्रावरुणयोः वीर्येण मरुता ओजसा क्षत्राणां क्षत्रपतिः क्षत्रपतिरसि क्षत्रपतिरिति क्षत्रपतिः अस्यति दिवः दिवस्पाहि पाहि समापवृत्रन् धराकृतिः समापवृत्रन् धराकृतिचीरहिं बुद्धियमनो अनुसञ्चरन्ति चरन्ति पर्वतस्य वृषभस्य पृष्ठे नावश्चरन्ति स्वसिचः यानाः इति स्वसिचः याना इति यानाः परं नाम तस्मै हुतमसि यमेष्टमसि असीत्यसि प्रजापतये प्रजापते एतानि
चातादिपरि तापभौमा भूमेति बभूमा कामास्ते कामामिति यते कामाः हेतुभुवः पुनस्तत् तन्नः भोस्तु अस्तु भयम् अयज्ञस्यामः श्याममलयः येना ययेनावितिर्हयेना सोमं ते सोमगुं सोमं ते क्रीणामि क्रीणामि ते सोमगुं सोमं ते क्रीणामि क्रीडामि ते क्रीडाम्योच्चस्वन्तमोच्चस्वन्तं क्रीडामि ते क्रीडाम्योच्चस्वन्तं क्रीणाम्योर्जस्वन्तमोर्जस्वन्तं क्रीणामि क्रीणाम्योर्जस्वन्तं पयस्वन्तं पयस्वन्तमोर्जस्वन्तं क्रीणामि क्रीणाम्योर्जस्वन्तं पयस्वन्तम् ऊर्जस्वन्तं पयस्वन्तं पयस्वन्तमोर्जस्वन्तमोर्जस्वन्तं पयस्वन्तं वीर्यावन्तं वीर्यावन्तं पयस्वन्तमोर्जस्वन्तमोर्जस्वन्तं पयस्वन्तं वीर्यावन्तं पयस्वन्तं वीर्यावन्तं वीर्यावन्तं पयस्वन्तं पयस्वन्तं वीर्यावन्तं अभिमादिशाहमभिमादिशाहं वीर्यावन्तं पयस्वन्तं पयस्वन्तं वीर्यावन्तमभिमादिशाहम् वीर्यावन्तमभिमादिशाहमभिमादिशाहं वीर्यावन्तं वीर्यावन्तमभिमादिशाहको शक्रमभिमादिशाहं वीर्यावन्तं वीर्यावन्तमभिमादिशाहको शक्रम् वीर्यावन्तमिति वीर्यावन्तम् अभिमादिशाहको शक्रमभिमादिशाहमभिमादिशाहको शक्रन्ते ते शक्रमभिमादिशाहमभिमादिशाहको शक्रन्ते अभिमादिशाहमित्यभिमादि साहम् शुक्रन्ते ते शुक्रको शुक्रन्ते शुक्रेण शुक्रेण ते शुक्रको शुक्रन्ते शुक्रेण ते शुक्रेण शुक्रेण ते शुक्रेण क्रीणामि क्रीणामि शुक्रेण ते शुक्रेण क्रीणामि शुक्रेण क्रीणामि क्रीणामि शुक्रेण शुक्रेण क्रीणामि चन्द्रं चन्द्रं क्रीणामि शुक्रेण शुक्रेण क्रीणामि चन्द्रं क्रीणामि चन्द्रं चन्द्रं क्रीणामि क्रीणामि चन्द्रं चन्द्रेण चन्द्रेण चन्द्रं क्रीणामि क्रीणामि चन्द्रं चन्द्रेण चन्द्रं चन्द्रेण चन्द्रेण चन्द्रं चन्द्रं चन्द्रेणावृतममृतं चन्द्रेण चन्द्रं चन्द्रं चन्द्रेणावृतम् चन्द्रेणावृतममृतं चन्द्रेण चन्द्रेणावृतममृतेनावृतेनावृतं चन्द्रेण चन्द्रेणावृतममृतेन अमृतममृतेनावृतममृतममृतेन सम्यक् सम्यदमृतेनावृतममृतममृतेन सम्यक् अमृतेन सम्यक् सम्यदमृतेनावृतेन सम्यक्ते सम्यदमृतेनावृतेन सम्यक्ते सम्यक्ते ते सम्यक् सम्यक्ते गोस्ते सम्यक् सम्यक्ते गोस्ते गोरस्मे अस्मे गोस्ते गोरस्मे अस्मे गोरस्मे चन्द्राणि चन्द्राण्यस्मे गोरस्मे चन्द्राणि अस्मे चन्द्राणि चन्द्राण्यस्मे अस्मे चन्द्राणि तपसस्तपसश्चन्द्राण्यस्मे अस्मे चन्द्राणि तपसः अस्मे इत्यस्मे चन्द्राणि तपसस्तपसश्चन्द्राणि चन्द्राणि तपसस्तनोस्तनोस्तपसश्चन्द्राणि चन्द्राणि तपसस्तनोः तपसस्तनोस्तपसस्तपसस्तनोरस्यसि तनोस्तपसस्तपसस्तनोरसि तनोरस्यसि तनोस्तनोरसि प्रजापते प्रजापतेरसि तनोस्तनोरसि प्रजापते प्रजापतेरस्यसि प्रजापतेर्वर्णो वर्णः प्रजापतेरस्यसि प्रजापतेर्वर्णः प्रजापतेर्वर्णो वर्णः प्रजापतेर्प्रजापतेर्वर्णस्तस्यास्तस्या वर्णः वर्णस्तस्या वर्णो वर्णस्तस्यास्ते ते तस्या वर्णो वर्णस्तस्यास्ते तस्यास्ते सहस्रभोषकं सहस्रभोषन्ते तस्यास्ते सहस्रभोषम् सहस्रकोशको सहस्रकोशं ते सहस्रकोशं
मदिते मदिते राजो राजस्ते मदिते राजः ते राजो राजस्ते ते राजश्रयन्ता राजस्ते ते राजश्रयन्ता विश्रयन्ता गो राजो राजश्रयन्ता अस्मे श्रयन्ता गो राजो राजश्रयन्तामस्मे श्रयन्तामस्मे ज्योतिरस्मे श्रयन्तामस्मे ज्योतिः अस्मे ज्योतिरस्मे अस्मे ज्योतिस्सोमविक्रजनि सोमविक्रजनि ज्योतिरस्मे अस्मे ज्योतिस्सोमविक्रजनि अस्मे इत्यस्मे ज्योतिस्सोमविक्रजनि सोमविक्रजनि ज्योतिस्सोमविक्रजनि तमस्तमस्सोमविक्रजनि ज्योतिस्सोमविक्रजनि तमः सोमविक्रयिणि सोमविक्रयिणि तमो मित्रो मित्रस्तमः सोमविक्रयिणि सोमविक्रयिणि तमो मित्रः सोमविक्रजनीति सोमा विक्रजनी तमो मित्रो मित्रस्तमस्तमो मित्रो नो मित्रस्तमस्तमो मित्रो नः मित्रो नो मित्रो मित्रो नो न एहि यानो न एहि इंद्रस्य सुमित्रधा इहि सुमित्रधा इंद्रस्य सुमित्रधा इंद्रस्योरुरुमिन्द्रस्य सुमित्रधा इंद्रस्योरुम् सुमित्रधा इति सुमित्रा दक्षिणं दक्षिणमुषन् दक्षिणं विष दक्षिणमुषन् रक्षध्वं
दधाते औदुम्बरेण राजन्यः ऊर्जमेवास्मिन् ब्रह्माद्यं दधाते आश्वत्थेन वैश्यः ईशमेवास्मिन् पुष्टिं दधाते धैर्यक्रोधेन दन्यः मित्राण्येवास्मै कल्पयते असो प्रतिष्ठित्यै हरिः ॐ ॐ नमः सामवेदाय ॐ आतो नमः द्रक्षुमा चायेन्द्रङ्गरा
Shaya
Oh
सहस्रमिदति शुक्रबृहस्पति वन्देतानि स्महे नित्यं वेदवाणी प्रवर्तते पूर्णं शास्त्रकल्लोलसङ्कुलम् विष्णुभक्तिमहावेगं वन्देऽहं सौनकार्णवम् ॐ देवीरभिष्टायमागो भवन्तु भीतये शय्यारभिस्रवन्तु नः यदायुधप्रथमभुस्त्रियो वृषावादभ्रतास्तनयं वेदि वृष्ट्या तनो वृडाति तन्दारुजुगोरुजन्यये नमोदस्त्रेधावि चक्रमे हविषादिधेम अङ्गान् समन्तान् हविषादिधेम यो अग्रहे पन्मास्याग्रभीता मुञ्चसे सत्या उतकाशये नम्परुष्परुणादिवेशायो अस्य यो अभ्रजावादजायश्चुष्को वनस्पतीन् सदतान् पर्वतांश्च शम्मे परस्मै गात्राय शमस्त्वराय मे शम्मे चतुर्भ्यो अन्येभ्यः शमस्तु तन्त्रे मम नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते अस्मश्मने येन गूढाशे अस्यासि नमस्ते प्रवतो न पाद्यतस्तपः समूहासि हृदयानस्तनोभ्यो मयस्तोकेभ्यस्कृधि प्रवतो न भान्नम एवास्तुभ्यन्नमस्ते हेतये तपोषे जगन्मः विद्मते धाम परमङ्गुहायत्समुद्रे अन्तर्निहितासिनाभिः जान्वा देवा असेजन्त विश्वयशं कृण्वाणा असनाय धृष्टम् सा नो मृडवितथे कृणानामस्यै ते नमो अस्तु देवी भगवस्यावर्चाधिष्यति वृक्षादिवस्रजम् महाबुद्धैव पर्वतोऽर्जुर्विदुष्वास्ता एषा ते राजन् कन्या वधूर्निधो यतायमा सा मातुर्पद्यतां गृहेथो भ्रातुरथो पितुः एषा ते कुलपाला जन्तामो ते परिदध्मसि योऽपितुष्वासाताशीष्टः समोऽप्याते असीतस्य ते ब्रह्मणा कश्यपस्य गयस्य च अन्तःकोशमेव जामयोऽपि नक्ष्यामि ते भगम् संस्रवन्तु सिन्धवः संवाताः संवादतृणाः इमै यज्ञं प्रतिभो मे जुषन्तां संस्थाप्येन हविषा जुहोमि इहैव हवमायातमह्यसं श्रावणाहुते मन्वर्धयता गिरः इहैतु सर्वो यः पशुरस्मिन् तिष्ठतु जालैः येन दीनां संश्रमन्त्युत्साहसस्तमक्षिताः तेभिर्मे सर्वैः संश्रावैर्धनं संस्थापयामसि एतद्विदः संस्रवन्ति क्षीरस्य चोदकस्य च तेभिर्मे सर्वैः संश्रावैर्धनं संश्रावयामसि ये मामास्या
राजमन्त्रिणाः अग्निस्तुरीयो यातुहासो अस्मभ्यमधिब्रवते सीसायाध्याः वरुणः सीसायाग्निरुपावती सीसं मणीन्द्रः प्रायच्छत्तदङ्कया तुचातनम् इदं विष्कन्धं सहत इदं बाधते अत्रिणाः अनेन विश्वाससहेया जातानि पिशाच्याः यदि नोकां हंसि यद्यश्वय्यदि पूरुषं तन्वासीसेन विद्यामो यथा नोऽसो अवीरः अमोर्यायन्ति योषितो हिरारोहीतवाससः अभ्रातारैव जामयस्तिष्ठन्तो हतवर्चसः तिष्ठावरे तिष्ठावर उदत्वं तिष्ठ मध्यमे कनिष्ठिका जनिष्ठादिनिष्ठादिद्धमनिर्मही शरस्य धमनीनां सहस्रस्य हिराणाम् अस्थुरिन्मध्यमा इमाः साकमन्ताः अनंसता परिवस्सिकतावती धनोर्बृहत्यक्रमीर् तिष्ठदेवयता सुखम् निर्लक्ष्म्यं ददाम्यान्निरलादिं सुवामसि अथया भद्रातानीनः प्रजाया अरातिं न यामसि निररणिं सविता सा विषट्पदोर्निर्हस्तजोर्वरुणो मित्रो अर्यमा तिरस्पभ्यमनोपतिरराणा प्रेमान् देवा सा विशः सौभागाय यत्त आत्मनि तन्वां घोरमस्ति यद्वाकेशेषु प्रतिचक्षणे वा सर्वं तद्वाचापहन्मो वयं देवस्त्वा सविता सोदयतो दृश्यापदीं वृषादतीं कोशेधान्तिहमामुता विवेद्यं मलाम्या अन्ता अस्मन्नाशयामसि मानो विजन्विव्याधिनो मोहाभिव्याधिनो विजन्वे अस्मद्दिशोधीरिन्द्रपातय विश्वञ्च अस्मच्छरावः पदन्तु ये अस्ताये चास्याः देवीर्मनुष्येशवो ममामित्रान् विविध्यत यो नस्तो यो अराणस्य जातमुदनिष्ठ्यो यो अस्माभिरसति रुद्रस्य रव्यायैकान् ममामित्रान् विविध्यतो यः सपत्नो यो सपत्नो यश्चद्दिशन्थपातिनः देवास्त्वं सर्वे धूर्वन्तो ब्रह्मवर्महुमान्तरम् अदारसद्भवतु देव सोमास्मिन् यज्ञे मारुतो मृडतानः मानो विददभिभावो अशस्तिर्मानो विदद्विजिनाद्देश्याय यो अद्य सेव्यो वधो गायूनामुदीरते युवन्तं मित्रावरुणावस्मद्यावयतं परि विरश्चयदमुतश्चयद्वधं वरुणयावय विमहद्धर्मायद्धवरीयो यावयावधम् शासयित्था महाौ अस्य विप्रसाहो अस्त्रतः नयस्य हन्यते सखा न दीयते कदाचन स्वस्तिदा विशां पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुरयेतु नः सोमपाभयङ्करः विनयेन्द्रवृधो जहिनीचायच्छपृतन्यतः रमङ्गमयातमोजो अस्माभिलासति विरक्षो विमृधो
समित्रस्याभिदासतः अपेन्द्रत्रिशतो मनोपलिध्यासतो पदम् विमहर्षर्मा यच्छवरीयो यापयापदम् अनसोऽर्यमुदायतां हृद्योतो हरिमाचते रोहितस्य वर्णेन तेन द्वापरिदध्वसि परिद्वारोहितैर्वर्णैर्दीर्घाकृत्वाय दध्वसि यथा यमारपा असरथो अहरितो भुवते या रोहिणीर्देवत्याः आगावो या उतरोहिणीः रूपं रूपं वयो वयस्ताभिष्टापरिदध्वसि सुखे सुते हरिमाणं रोपणाकासु दध्वसि अथो हारिद्रमे सुते हरिमाणं निदध्वसि नक्तं जातास्योषधे रामे कृष्णे असिग्निता इदं राजनिरजय किलासं फलितं जयते किलासं च फलितं च निरितो नाशया प्रसादे आत्मा स्वविशतां वर्णः परा शुक्लानि पातया असीदन्ते प्रणयनमास्तानमसीदन्तव असिक्यस्योषधे निरितो नाशया प्रसादे अस्थितस्य विलासस्य तनोजस्य जयध्वनि रोष्याकृतस्य ब्रह्मणा लक्ष्मश्वेतमानीनशम् सुपर्णो नाम प्रथमस्तस्य त्वं वित्तमासिता तदा आसुरीयुधाधिकारोपं चक्रे वनस्पतीन आसुरीचक्रे प्रथमे दङ्गीलासभेषजमिदङ्गीलासनाशनम् अहीनशक्तिलासं सरोपानकरध्वजम् सरोपा नाम ते माता सरोपो नाम ते पिता सरोपकृत्वमोषधे सा सरोपभिलङ्कृभिः श्यामा सरोपङ्कराणि पृथिव्या अधिधृता इदमोषप्रसादय पुनः रूपाणि कल्पय यदग्निरापो अदाहत् प्रविश्य यत्र गन्धर्वधतो नमांसि तत्र ताहुः परमं जनित्रं सनस्तं विद्वान् परिवृन्दिलक्ष्मन् यद्यर्चर्यदिवासि शोतिष्यकल्येषि यदि वाते जनित्रम् रोढरुनामास्य हरितस्य देवसनस्तं विद्वान् परिवृन्दिलक्ष्मन् यदि शोको यदि वाभिशोको यदि वाराज्यो वरुणस्यासि पुत्रः रोढरुनामास्य हरितस्य देवसनस्तं विद्वान् परिवृन्दिलक्ष्मन् नमश्चेताय तक्मने नमो रोराय शोषे कृणोमि यो अन्येद्युरो भयद्युरभ्ये निर्दीयकाय नमो अस्तु तक्मने आरे एतावस्पुरस्तु हेतिर्थे वासो असते आरे अश्मायमस्याथ सखासावस्मभ्यमस्तु राभिस्सखेन्द्रो भगः सविता चित्रराधाः यो यन्नः प्रवतो न पान्मरोदः सूर्यध्वजसः शर्मा यच्छात सप्रथाः शिशोदता मृडता मृडयानस्तनोभ्योमयस्तोकेभ्यः स्पृधि अमोः पाले मृदाट्पस्त्रिसप्तानच्चारायवः तासाञ्चरायोभिर्वयमक्ष्या आवभिर्व्ययामस्य खायोः परिपन्थिनाः विशोच्चेतकृन्तदीपिनाकमिव बिभ्रति विश्वः पुनर्भुवा मनोसा वृद्धा रायवाः न
वर्णार्भणा अभिदाविषुः वेणोरद्धाय भावितो समृद्धा अघायवाः प्रेतं पादौ प्रस्फुरतं वहातं प्रणतो गृहान् इन्द्राण्येषु प्रथमाधीता मूषिका पुरः उपप्रागात् देवो अग्निरक्षोहामि पचातनः दहन्नपद्वयामिनो यातुधानान्यमेदिनाः प्रतीतः यातुधानां प्रतीदेवकिमेदिनाः प्रतीते कृष्णवर्तने सन्दाः यातुधान्याः यादशा पशपानेन याघं मूलमादधे यादशहरणाय जातमादेभे गोकवत्तुसा पुत्रवत्तु यातुधानी स्वसाहारमुदनत्यम् तथा विगोरीकेश्यो यातुधान्यो विकृत्यन्तापरायाः अभिवर्तेन मणिनायेनेन्द्रो अभिवावृते तेनास्मान् ब्रह्मणस्पतेभिराष्ट्राय वर्धया अभिवृत्य सपत्नानभिजानो अनादयः अभिप्रेतन्यन्तं तिष्ठाभियो नो दुरस्यति अभित्वा देवः साविताभिसोमो अविवृधते अभित्वा विश्वा भूतान्यभिभक्तो शाससि अभिभक्तो अभिभवः सपत्रक्षयानो मणिः राष्ट्राय मह्यं मध्यतां सपत्नेभ्यः पराभुवे